नमो आयिर्याणं नमो उवज्जायाणं नमो लोए सव्वसाहुणम् मङ्गलं भगवान् वीरो मङ्गलं गौतमो गणी मङ्गलं कुन्दकुन्दार्यो जैनधर्मोऽस्तु मङ्गलं सर्वमङ्गलमाङ्गल्यं सर्वकल्याणकारकं प्रधानं सर्वधर्माणां जैनं जयतु शासनं जैनं जयतु शासनम् इन्दसदवन्द्याणं तिहु अणहितमधुरविसदवकाणम् अन्तातीतगुणाणं नमोज्झिणाणं जिदभवाणम् ओम नमः सिद्धेभ्यः। अस्मिन् भवने संस्कृतं शिबिरम् इति आयोज्यमानं वर्तते। वस्तुतः अस्मिन् शिबिरे प्रायः सर्वाणि एव कार्याणि संस्कृतमयानि एव वर्तन्ते अथवा जायमानानि वर्तन्ते। तस्मिन् एव क्रमे प्रवचनशृङ्खलापि संस्कृतभाषायामेव जायमाना वर्तते। नाम प्रवचनानि अपि संस्कृतभाषायाम् एव वर्तन्ते इति प्रमोदस्य विषयः वर्तते। किम् इति चेत् यतोहि अस्माकं ये ग्रन्थाः सन्ति प्रतिपादिताः सन्ति वस्तुतः मूलगाथा तु प्राकृते अस्ति इति स्वीक्रियते, तथापि टीकाग्रन्थाः सन्ति अथवा सूत्रग्रन्थाः सन्ति ते तु संस्कृतभाषायामेव निबद्धाः सन्ति। अतएव अस्माकं तत् प्रयासः भवेत् यत् संस्कृतभाषायाः ज्ञानम् अपि भवेत्, अनन्तरम् अभ्यासोपि भवेत् यत् यत्किमपि लिखितं तत् संस्कृतभाषायां वक्तुमपि अस्माकं सामर्थ्यं भवेत्, अनन्तरं च यत्किमपि अत्र लिखितं भवेत् तत् सरलरीत्या कथम् उपस्थापयितुं वयं शक्नुमः संस्कृतभाषायाम् इत्यपि प्रयासः सर्वे नाम प्रयासः अस्माभिः कार्या इति। इदानीम् अस्माभिः अस्मिन् प्रवचने पञ्चास्तिकायस्य ग्रन्थस्य तृतीया गाथा स्वीक्रियते। तत्र तृतीया गाथा वर्तते पञ्चास्तिकायसङ्ग्रहस्य। यदि अत्र ग्रन्थः भवति चेत् नीत्वा आगच्छन्तु, यतोहि टीका या लिखिता वर्तते संस्कृतटीका तन्माध्यमेनैव अस्माभिः व्याख्यानं क्रियते। अत एव किञ्चित् निवेदनं वर्तते। यदि इदानीम् अस्माकं समीपे एषः प्रसिद्धः ग्रन्थः वर्तते पञ्चास्तिकायसङ्ग्रहः इति नामकस्य। अस्य ग्रन्थस्य प्रणेता कोऽस्ति इति चेत् आचार्यकुन्दकुन्ददेवः। आचार्यकुन्दकुन्ददेवः अस्माकं समग्रजैनपरम्परायां तादृशः आचार्यः बभूव सः सर्वमान्यः वर्तते। वस्तुतः केचन आचार्याः सन्ति ते कुत्रचित् नाम तेषां मतानि न स्वीक्रियन्ते, एतादृशाः अपि आचार्याः भवन्ति, परन्तु आचार्यकुन्दकुन्दप्रवरः एतादृशः आचार्यः भवति यत् तेषां मतानि सर्वत्र प्रायः स्वीक्रियन्ते एव। तादृशः सर्वमान्यः आचार्यः अयं वर्तते। अस्य आचार्यस्य विदेहगमनमपि श्रूयते, नाम अनेन आचार्येण विदेहगमनमपि कृतम् इत्यपि श्रूयते। तत्र विदेहक्षेत्रं गत्वा तत्र सीमन्धरभगवतः वाणीं श्रुत्वा ततः आगत्य अत्र भरतक्षेत्रस्य जीवानां कृते 84 प्राभृतग्रन्थाः रचिताः सन्ति। तेषु अन्यतमः पञ्चास्तिकायग्रन्थः वर्तते। अस्य च ग्रन्थस्य प्रतिपादनविषयः कः अस्ति इति चेत् पञ्चास्तिकायानां स्वरूपमेव। पञ्चास्तिकायाः के भवन्ति इति चेत् के भवन्ति? जीवः एकः, द्वितीयः पुद्गलः, तृतीयः धर्मः, चतुर्थः अधर्मः, अन्तिमः आकाशः। एते पञ्चास्तिकायाः भवन्ति। तेषामेव चर्चा अस्मिन् ग्रन्थे शीघ्रतया अहं वच्मि इति आदेशः प्राप्तः। किञ्चित् सरलरीत्या वक्तव्यमिति अहं सरलरीत्या वदामि। इदानीं तत्र पञ्चास्तिकायानां स्वरूपस्य वर्णनम् एव अस्मिन् ग्रन्थे वर्तते। स एव विषयः अस्य ग्रन्थस्य वर्तते। इदानीं
तृतीया गाथा या वर्तते तस्याः पाठः कर्तव्यः। अनन्तरं यत् संस्कृतछाया वर्तते तस्यापि पाठः कर्तव्यः। तदनन्तरम् अस्याः गाथायाः किं तात्पर्यं तदपि अस्माभिः क्रियते। प्रथमं तावत् पाठः। समवाओ पञ्चर्णं समोत्तिजिणोत्तमे हिं पर्णत्तं सोचेव हवदिलो तत्तो अमियो अलो ओखम। समवायः पञ्चानां समय इति जिनोत्तमैः प्रज्ञप्तं स च एव भवति लोकस्तत्तो अमितो लोकः खम्। अत्र तात्पर्यं वक्तव्यं किञ्चित्। समवायः पञ्चानां, कुत्रचित् समवादः पञ्चानाम् इत्यपि उच्यते। किमर्थम् इति चेत् यतोहि प्राकृतभाषायां किं लिखितं वर्तते, समवाओ, तस्य संस्कृतानुवादः समवादः इत्यपि वक्तुं शक्यते, पुनश्च समवायः इत्यपि वक्तुं शक्यते। अत एव मूले तु एकमेव समवाओ इत्येव, परन्तु तस्य संस्कृते अनुवादः अथवा संस्कृते भाषानुवादः द्वयमपि वक्तुं शक्यते, समवादः समवायः वा। अनन्तरं पञ्चानां नाम पञ्चास्तिकायानाम् इत्येव अर्थः स्वीकर्तव्यः। पञ्चास्तिकायाः उक्ताः इदानीमेव उक्ताः वर्तन्ते। तत्र पञ्चानां समवादः समवायः वा। समयः इति समयस्य स्वरूपं किम् इत्येव अस्माकं प्रवचनस्य विषयः इदानीं वर्तते। तर्हि तत्र समयस्य स्वरूपं किम् इति चेत् पञ्चानां पञ्चास्तिकायानां समवायः समवादः वा समयः पदार्थः वर्तते इति जिनोत्तमैः। जिनः एव उत्तमः अथवा जिनाः ये उत्तमाः तैः जिनोत्तमैः सर्वज्ञैः प्रज्ञप्तं नाम उक्तं वर्तते। कस्य स्वरूपम् उक्तं वर्तते, समयः इत्यस्य। कीदृशः समयः, पञ्चानां पञ्चास्तिकायानां समवायः अथवा समवादः इत्येव। इदानीं समयशब्दस्य यः अर्थः स एव अर्थः प्रायः आगमशब्दस्यापि वर्तते। कथमिति चेत् कानिचन उदाहरणानि अहं वदामि, तदनन्तरं भवद्भिः ज्ञास्यते। एकं समयशब्दस्य अर्थः भवति मतम् इति स्वीकृतं। किं वर्तते चेत् मतं, स एव अर्थः आगमशब्दस्यापि वर्तते। किं वर्तते, कथं न भवति भो, तत्र वेदान्तसमयः इत्युच्यते, तथैव वेदान्तागमः इत्यपि वक्तुं शक्यते, कोशे प्रमाणितं वर्तते। समयशब्दस्य अर्थः मतम्, आगमशब्दस्यापि मतम् इति अर्थः भवति। समयागमशब्दयोः साम्यं तत्र अस्माभिः दृष्टं वर्तते। क्वचित् साम्यं दृश्यते, क्वचित् साम्यं न दृश्यते। कुत्र दृश्यते इति चेत् मते अर्थे। मतं यद् अर्थः अस्माभिः स्वीकृतः वर्तते तत्र समयशब्दस्यापि व्यवहारः आगमशब्दस्यापि व्यवहारः वर्तते। तथैव सिद्धान्तः इति एकः अर्थः वर्तते, तत्रापि समयशब्दस्यापि व्यवहारः आगमशब्दस्यापि व्यवहारः वर्तते। इति अस्माकं समयः नाम सिद्धान्तः, अथवा इति अस्माकम् आगमः नाम इति अस्माकं सिद्धान्तः इति सिद्धान्ते रूपे अर्थेपि साम्यम् अस्माभिः दृश्यते। अनन्तरम् एकः अर्थः भवति लोकः। कः अर्थः भवति, लोकः। सः अर्थः समयशब्दस्यापि वर्तते, आगमशब्दस्यापि वर्तते। पुनश्च कथं वर्तते इति तु टीकायां प्रतिपादितमेव वर्तते, अग्रे अस्माभिः दृश्यते एव। अनन्तरम् एकः अर्थः भवति ज्ञानं समयस्य। कथमिति चेत् सम् उपसर्गपूर्वकेन इण्गतौ धातोः अच प्रत्यये सति समयः इति शब्दः निष्पद्यते, तस्य अर्थः ज्ञानम् इति वर्तते। तथैव आगमशब्दः अपि कथं निष्पन्नः वर्तते इति चेत् आङ् इति उपसर्गपूर्वकेन गम् इति धातोः अच प्रत्यये सति आगमशब्दोऽपि निष्पन्नः वर्तते, तस्यापि अर्थः ज्ञानम् इति वक्तुं शक्यते। कथमिति चेत् यतोहि ये धातवः गत्यार्थकः भवन्ति तेषाम् अर्थः ज्ञाने रूपे अर्थेपि व्यवहारः दृश्यते। तथैव अत्रापि समयस्य शब्दस्य अर्थः ज्ञानं यथा भवति तथैव आगमशब्दस्यापि ज्ञानम् अर्थः भवितुं शक्यते। अनन्तरं च सम्यक् ज्ञानम्
इत्यपि अर्थः समयशब्दस्यापि वर्तते पुनश्च आगमशब्दस्यापि वर्तते इति सर्वत्र साम्यं दृष्ट्वा अस्माभिः वक्तुं शक्यते किं समयशब्दस्य यः अर्थः स एव आगमशब्दस्यापि अर्थः भवति। स्वीकृतं यत्किमपि मया उच्यते तत् अवगम्यते भवद्भिः किम् उक्तं यः अर्थः समयशब्दस्य स एव आगमशब्दस्यापि भवितुं शक्यते। अनन्तरम् एकं कुत्रचित् भिन्नतापि दृश्यते कुतः इति चेत् समयशब्दस्य सङ्केतः इति अर्थः भवति परन्तु आगमशब्दस्यापि वर्तते तथा न। समयशब्दस्य कालः इति एकः अर्थः भवति आगमशब्दस्य सः अर्थः भवति तथा न। एकम् अपि आगमशब्दस्य यथा प्रमाणत्वेन अर्थः स्वीकृतः वर्तते यतोहि आगमप्रमाणम् इत्युच्यते अस्माभिः परन्तु समयप्रमाणम् इति वक्तुं शक्यते तथा न वक्तुं शक्यते तत्र भिन्नतापि वर्तते। अत एव प्रायः इति शब्दः निवेशितः वर्तते नाम प्रायः समयागमशब्दयोः साम्यम् अस्माभिः दृश्यते। प्रकरणेपि समय इति शब्दः उक्तः वर्तते तत्र समवायः पञ्चानां समयः समयस्य शब्दस्य एव स्वरूपम् अस्माभिः इदानीं वक्ष्यते। तत्र समय इति शब्दस्य अर्थः अत्र किम् अस्ति इति चेत् आगमः इत्येव अर्थः स्वीकर्तव्यः। कः अर्थः अस्ति इत्यत्र समयशब्दस्य आगमः इत्येव अर्थः स्वीकर्तव्यः। इदानीं समयः त्रिधा वर्तते नाम त्रयो भेदाः वर्तन्ते समयस्य के इति चेत् प्रथमः वर्तते शब्दसमयः। कः वर्तते शब्दसमयः। द्वितीयः कः वर्तते प्रथमः शब्दसमयः द्वितीयः ज्ञानसमयः। कः तृतीयः कः वर्तते अर्थसमयः। प्रथमः तावत् शब्दसमयः द्वितीयः ज्ञानसमयः तृतीयः अर्थसमयः। पुनश्च तेषां समयशब्दानाम् अर्थाः के भवन्ति इति चेत् शब्दसमयस्य कः अर्थः इति चेत् द्रव्यागमः। कः अर्थः समयशब्दस्य मनसि अवधारणीयमेतत् यतोहि अग्रिमे अस्माभिः टीका पठ्यते तत्र यदि एतादृशाः अर्थाः मनसि नायान्ति चेत् तत्र टीकापि अस्माभिः पठितुं न शक्यते। अत एव एतादृशाः अर्थाः मनसि स्यादेव। किमुक्तम् इति चेत् शब्दसमयस्य कः अर्थः द्रव्यागमः इत्येव। अनन्तरं द्वितीयः कः समयः ज्ञानसमयः तस्य कः अर्थः भावागमः इति वक्तं। कः अर्थः तृतीयः अर्थसमयः तस्य अर्थागमः। कः अर्थः अर्थागमः इति स्वीकर्तव्यः। इदानीं शब्दसमयः तस्य च द्रव्यागमः अर्थः। द्वितीयः ज्ञानसमयः तस्य च भावागमः इति अर्थः। तृतीयस्तावत् किम् अर्थसमयः तस्य च अर्थागमः इति अर्थः। इदानीम् एतेषां समयशब्दानाम् अथवा समयानाम् अथवा आगमानां स्वरूपं किं वर्तते तत्सर्वं टीकायां लिखितं वर्तते तदेव अस्माभिः पठ्यते। तत्र तात्पर्यवृत्ति इति एका टीका वर्तते केन लिखिता जयसेनेन आचार्येण लिखिता वर्तते। एका अपरापि टीका वर्तते काचसा इति चेत् समयव्याख्या। सा टीका केन लिखिता आचार्यामृतचन्द्रेण। सा न पठ्यते इदानीम्। अधुना तात्पर्यवृत्तिः टीका वर्तते तत्रापि द्वितीयः नाम आगतं द्वितीयं यद् वर्तते तत् अत्र योजनीयं तद्यथा ततः इदानीं समयशब्दस्य एव स्वरूपं तत्र वर्णितं वर्तते तदेव अस्माकं विषयः वर्तते। तद्यथा समयशब्दस्य शब्दज्ञानार्थभेदेन पूर्वोक्तमेव त्रिधा व्याख्यानं विव्रीयते। विव्रीयते नाम वर्णनं क्रियते। कस्य वर्णनं क्रियते यत् पूर्वोक्तं। पूर्वं किमुक्तम् इति चेत् समयशब्दस्य त्रयो अर्थाः भवन्ति। प्रथमः एकः कः अर्थः शब्दसमयः द्वितीयः ज्ञानसमयः तृतीयश्च तेषामपि अर्थाः अपि उक्ताः वर्तन्ते। इदानीमेव पञ्चानां जीवाद्यस्तिकायानां प्रतिपादकः वर्णपदवाक्यरूपः वादः पाठः शब्दसमयः द्रव्यागम इति यावत्। पञ्चानां टीकायां लिखितं वर्तते। पञ्चानाम् इति शब्दः
तस्य तात्पर्यं किम् इति चेत् पञ्च जीवाद्यस्तिकायानां पञ्च अस्तिकायाः भवन्ति, तत्र जीवाद्यस्तिकायानाम् एव प्रतिपादकः, तेषां यत्र प्रतिपादनं वर्तते तावत् वर्णपदवाक्यरूपः, एकः वर्णरूपः, एकः पदरूपः, तृतीयश्च वाक्यरूपः इति वर्णपदवाक्यरूपः। वादः, वादः नाम पाठः, पाठः नाम कथनं यत्र भवति सः शब्दसमयः एव वर्तते, तस्य च अर्थः द्रव्यागमः वर्तते इति अस्माभिः पठितम्। इदानीमपि आगमः इति शब्दः श्रूयते, अनन्तरं च कस्य अर्थस्य प्रतीतिः भवति? शास्त्रमस्ति, अस्माकं पार्श्वेपि एकं शास्त्रमस्ति अथवा एकः ग्रन्थः अस्ति। कः ग्रन्थः इति चेत् पञ्चास्तिकायसङ्ग्रहः इति एकः ग्रन्थः वर्तते इति अस्माकं प्रतीतिः अस्ति तादृशी। अत एव आगमशब्दस्य तस्मिन् अर्थे व्यवहारः अस्माभिः क्रियते एव, प्रधानतया तत्र एव व्यवहारः अस्माभिः दरीदृश्यते। इदानीं वर्णपदवाक्यरूपः इत्युक्तः, तस्य किञ्चित् व्याख्यानं कर्तव्यं। किं वर्णरूपः अपि आगमः भवति? भवद्भिः कुत्रचित् श्रुतं वर्णरूपः आगमः इति वक्तुं शक्यते? आगमस्तावत् वाक्यरूपः एव भवति, वर्णरूपः आगमः, पदरूपः आगमः इति कथं वक्तुं शक्यते? तत्र किं वर्तते? बीजाक्षरं वर्तते। किं बीजाक्षरं? तत्र तावत् ओम् इति शब्दः वर्तते। वस्तुतः ओङ्कारः इति शब्दः कैश्चित् विद्वद्भिः तस्य वर्णत्वम् उक्तं वर्तते, कैश्चिच्च पदत्वम् उक्तं वर्तते। नाम ओङ्कारः पदमपि अस्ति, वर्णः अपि अस्ति इति वक्तुं शक्यते। अथवा अ इति तु वर्णः एव वर्तते, न च पदम्। अ इति यत् वर्णः वर्तते, पदं वर्तते, तस्य आगमत्वं वर्तते न वा? तद्रूपकः आगमः अस्ति न वा? यतोहि बीजाक्षरमपि आगमः इति वक्तुं शक्यते। अत एव अत्र वर्णरूपः वादः अथवा वर्णरूपस्य वादः कथनम् इति आगमः, द्रव्यागमः इति वक्तुं शक्यते। अनन्तरं च पदरूपः, पदरूपः नाम साक्षात् ओङ्कारः इत्येव आगमः भवति, तस्यापि आगमसंज्ञा वक्तुं शक्यते। अत एव पदरूपः आगमः कीदृशः? ओङ्काररूपः अथवा हीम् इत्यादयः अनेके नाम विविधानि बीजाक्षराणि वर्तन्ते, तेषामपि आगमत्वं स्वीकृतं वर्तते अस्माकं शास्त्रेषु। अनन्तरं च वाक्यरूपः, एतत् सर्वं वाक्यमेव, अथवा मन्त्राः ये निगदिताः वर्तन्ते ते सर्वेपि वाक्यरूपाः एव भवन्ति। अत एव वक्तुं शक्यते वाक्यरूपः अपि आगमः वर्तते। प्रधानतया वाक्यरूपे आगमे व्यवहारः क्रियते, तथापि वर्णरूपः आगमः अपि अस्ति, अनन्तरं पदरूपः आगमः अपि अस्ति इति। अनन्तरं च आगमः यः अस्ति सः कीदृशः? द्वादशाङ्गरूपः। यतोहि तत्र रत्नकरण्डशावकाचारग्रन्थेपि तत् स्वरूपं निगदितं वर्तते। तत् किम् इति चेत् आप्तोपज्ञमनुलङ्घ्यं मद्रष्टेष्टविरोधकं तत्वोपदेशकृत्सार्वं शास्त्रं कापथघट्टनं। द्वादशाङ्गातिरिक्तस्य ग्रन्थस्य आगमसंज्ञा भवितुं शक्यते न वा इति एकः प्रश्नः। किम् उक्तम् इति चेत् यतोहि अयं पञ्चास्तिकायसङ्ग्रहः वर्तते, प्रायः आप्तोपज्ञम् एतद् वर्तते न वा? आप्तेन कथितं वर्तते न वा? साक्षात् आप्तेन कथितं न वर्तते। अथवा आत्मानुशासनम् इति एकं शास्त्रं वर्तते अथवा एकः ग्रन्थः वर्तते, सः ग्रन्थः साक्षात् आप्तेन उक्तं वर्तते। आप्तः नाम अरहन् परमेष्टि इत्येव अर्थः स्वीक्रियते। साक्षात् अरहन् परमेष्टिभिः उक्तं वर्तते आत्मानुशासनं, तत्र तु कुतः आगमसंज्ञा भवितुं शक्यते? यतोहि द्वादशाङ्गातिरिक्तस्य ग्रन्थस्य आगमसंज्ञा व्यवहारेण भवति इति वक्तव्यं। केन नयेन? व्यवहारनयेन, निश्चयनयेन तु यत् आप्तेन उक्तं तत्र एव आगमसंज्ञा अस्माभिः करणीया वर्तते। इदानीं कः हेतुः? केन हेतुना तत्र आगमसंज्ञा अस्माभिः विधीयते? तत्र अस्माकम् आगमे तावत् हेतुद्वयम् उक्तम्। एकः हेतुः वर्तते कल्पनारहितत्वात्। कः हेतुः?
कल्पनारहितत्वात्। प्रायस्तु कथासु कल्पना क्रियते, परन्तु तादृशी कथा अस्माकं ग्रन्थे नास्ति। कथापि वर्तते, सापि काल्पनिकी न वर्तते। अतएव अस्माकं ग्रन्थाः ये सन्ति ते प्रामाणिकाः वर्तन्ते, तेषाम् आगमसंज्ञा वर्तते इति वक्तव्यमेव। यतोहि कल्पनारहितत्वं तेषां ग्रन्थानां वर्तते, तत्र किमपि कल्पना नास्ति एव। परम्परायाम्, आचार्यपरम्परायां यद् ज्ञानं वर्तते तद् ज्ञानम् एव अत्र निबद्धं वर्तते। अतएव एतादृशानां ग्रन्थानामपि आगमसंज्ञा भवेदेव। अपरः हेतुः उक्तः कः इति चेत् ज्ञानविज्ञानमुनिभिः रचितत्वात्। कः हेतुः? ज्ञानविज्ञानमुनिभिः रचितत्वात्। वस्तुतः एतादृशाः ग्रन्थाः अपि सामान्यजनैः रचिताः न वर्तन्ते। सामान्यजनाः तेषां बुद्धिरपि उपक्षीणा वर्तते, तैः एतादृशाः ग्रन्थाः न रचिताः वर्तन्ते, अपि तु कैः रचिता? ज्ञानविज्ञानयुक्तमुनिभिः रचिताः सन्ति। तादृशाः मुनयः सन्ति ये सत्यवादिनः सन्ति, ते नाम अहिंसारूपस्य आचरणं पालयन्ति। तादृशाः ये मुनयः सन्ति तैः मुनिभिः एतादृशाः ग्रन्थाः रचिताः सन्ति। अतएव एतादृशानां ग्रन्थानामपि आगमसंज्ञा स्यादेव इति। अनन्तरम् इति एकः समयः, तस्य चर्चा अस्माभिः कृता वर्तते। कः समयः? शब्दसमयः। तस्य च कः अर्थः? द्रव्यागमः इत्येव अर्थः। किमपि नाम यत्किमपि प्रष्टव्यं भवद्भिः, कोऽपि प्रश्नः वर्तते चेत् कर्तुं शक्यन्ते भवन्तः। अग्रिमं तावत् तेषामेव पञ्चानां मिथ्यात्वोदयाभावे सति संशयविमोहविभ्रमरहितत्वेन सम्यक् अवायः बोधः निर्णयः निश्चयः ज्ञानसमयः अर्थपरिच्छित्ति भावश्रुतरूपः भावागमः इति यावत्। इति अपरः इति अपरः ज्ञानसमयः। तत्र ज्ञानसमयः तस्य च कः अर्थः कृतः? भावागमः इत्येव अर्थः अस्माभिः कृतः वर्तते। इदानीं तत्स्वरूपं प्रतिपाद्यते। तेषामेव पञ्चानां, तेषां केषां? जीवाद्यस्तिकायानां, ये जीवादयः अस्तिकायः सन्ति तेषामेव पञ्चानां मिथ्यात्वोदयाभावे सति, मिथ्यात्वकर्मणः उदयस्य अभावे सति, यदा मिथ्यात्वस्य उदयस्य च अभावः वर्तते तस्मिन् काले संशयविमोहविभ्रमरहितत्वेन, संशयस्य अभावे सति, रहितत्वे सति, विमोहस्य रहितत्वे सति, विभ्रमस्य च रहितत्वे सति सम्यक् यत् अवायः वर्तते, अवायो नाम ज्ञानमेव। यतोहि अव इति उपसर्गपूर्वकेण इण् गतौ इति धातोः पुनन्तरम् अच् प्रत्यये सति अवायः इति शब्दः निष्पद्यते। तस्य च अर्थः कः भवति इति चेत् ज्ञानम् इत्येव। पुनश्च यदि समवायः, सम इति उपसर्गस्य अपि तत्र योजनं क्रियते, तदनन्तरं कः अर्थः प्रतीयते? सम्यक् ज्ञानमेव। अवायशब्दस्य अर्थः ज्ञानं, समवायः इत्यस्य कः अर्थः तदानीं? सम्यक् ज्ञानम् इत्येव अर्थः। अनन्तरं च सम्यक् अवायः नाम सम्यक् ज्ञानं, सम्यक् ज्ञानस्य तात्पर्यं किम् इति चेत् बोधः, बोधो नाम ज्ञानमेव। निर्णयः, निश्चयः एव ज्ञानसमयः इत्युच्यते। इदानीम् अस्माभिः उक्तं भावागमः इत्युक्ते सम्यक् ज्ञानमेव भावागमः वर्तते अथवा ज्ञानसमयः भवति। ज्ञानसमयः अथवा भावागमः सम्यक् ज्ञानं भवति, आगमः ज्ञानं भवति इति कुत्रचित् अस्माभिः व्यवहारः दृष्टः? कः प्रश्नः मम? भवद्भिः उत्तरं दातव्यं, भवद्भिरेव। कः प्रश्नः इति चेत् कुत्रचित् भवद्भिः आगमशब्दस्य सम्यक् ज्ञानरूपे अर्थे व्यवहारः दृष्टः? आगमशब्दस्य सम्यक् ज्ञानम् इति कुत्रचित् भवद्भिः पठितम्, अत एव अहं पृच्छामि। कुत्र पठितम् इति यदि अहं वदामि अहं, तत्र परीक्षामुखसूत्रम् इति एकः ग्रन्थः वर्तते। अनन्तरं तावत् न्यायदीपिकापि वर्तते। तत्र आगमस्य लक्षणं किम् उक्तं? कोऽपि वक्तुं शक्नोति? आगमस्य लक्षणं किम् उक्तम्? आगमप्रमाणस्य वदतु भो। आप्तवचनादिनिबन्धनमर्थज्ञानम् आगमः।
आगमस्तावत् ज्ञानं, कस्य ज्ञानम्? अर्थस्य ज्ञानं। कीदृशः अर्थः? आप्तवाक्यादिनिबन्धनः अर्थः। आप्तवाक्यानि निबन्धानि यत्र तादृशः अर्थः, तस्य च अर्थस्य यत् ज्ञानं वर्तते, नाम सम्यक् ज्ञानं यद् वर्तते, पदार्थानां यत् ज्ञानं वर्तते, तदेव आगमः इत्युच्यते। आगमशब्दस्य व्यवहारः सम्यक् ज्ञाने अस्माभिः दृष्टमेव। दृष्टं न वा? दृष्टमेव। अतएव अत्रापि आगमशब्दस्य तावत् कः अर्थः क्रियते? सम्यक् ज्ञाने रूपे अर्थे। अवगतम्? पुनः यदि प्रश्नाः सन्ति चेत् वक्तुं भवद्भिः शक्नुवन्ति। अग्रिमं तावत् तेन द्रव्यागमरूपशब्दसमयेन वाच्यः कस्य इदानीं परिभाषा क्रियते? अर्थसमयस्य। अर्थसमयस्य कः अर्थः प्रोक्तः? अर्थागमः इत्येव। तदानीम् अत्र तु कः अर्थ? प्रथमं तावत् परिभाषा वक्तव्या। तेन द्रव्यागमरूपशब्दसमयेन वाच्यः इति एकं विशेषणम्। अनन्तरं भावश्रुतरूपज्ञानसमयेन परिच्छेद्यः इति द्वितीयं विशेषणं। किं प्रथमं? द्रव्यागमरूपशब्दसमयेन यः वाच्यः भवति, भावश्रुतरूपज्ञानसमयेन परिच्छेद्यः भवति। तृतीयं पञ्चानाम् अस्तिकायानां समूहः यः भवति, तादृशः अर्थसमयः वर्तते, स च अर्थागमरूपः वर्तते। इदानीं किं वर्तते? लोकः आगमः भवति अथवा लोकः समयः वर्तते। अत्र लोकस्य एव परिभाषा प्रदत्ता वर्तते। वस्तुतः लोकः एव। लोकः आगमः भवति इति कुत्रचित् भवद्भिः श्रुतं वर्तते। अस्माभिः तत्र समयशब्दे प्रमाणानि अपि दीयन्ते। तत्र कथम् आगमशब्दस्य सम्यक् ज्ञाने रूपे अर्थे व्यवहारः, पुनश्च कथम् आगमशब्दस्य शास्त्रेषु व्यवहारः। तर्हि अत्रापि लोकः इति अर्थः क्रियते। तदानीं लोके रूपे अर्थे भवद्भिः व्यवहारः दृष्टः वा आगमशब्दस्य? तत्र प्रमाणं दातव्यं, तदेव अर्थः भवितुं शक्नोति इति अहं वदामि। हा, वदतु। हाँ, डायरेक्ट तो नहीं, पर जैसे लोक की जब हम परिभाषा देखते हैं तो फिर यत्र जीवादि पंचास्तिकाय विलोक्यन्ते अथवा षड्द्रव्यानि यत्र विलोक्यन्ते इति लोकः, तो फिर वही षड्द्रव्य जो है वो आगम में भी देखे जा रहे हैं। तो इस हिसाब से लोक और आगम ये बराबर। व्युत्पत्ति दिशा तेन उक्तम। किम् उक्तम्? अत्रैव लिखितं वर्तते अन्तिमे, लोक्यन्ते दृश्यन्ते जीवादि पदार्थाः यत्र सः लोकः। लोक्यन्ते नाम दृश्यन्ते। दृश्यन्ते नाम अस्माभिः यत्र दृश्यन्ते जीवादयः पदार्थाः सः लोकः भवति। वस्तुतः अयम् अर्थः लोकस्य, तत्र भवद्भिः यः लोकस्य व्युत्पत्ति उक्ता वर्तते, तया व्युत्पत्त्या तथा न वक्तुं शक्यते। यतोहि लोक्यन्ते दृश्यन्ते, अस्माभिः दृश्यन्ते, तथापि व्युत्पत्तिदिशा तु वक्तुं न शक्यते। तत्र अन्यत् किमपि प्रमाणं दातव्यं वर्तते। अन्यं किमस्ति इति चेत् त्रयो हि नयाः वर्तन्ते। एकः नयः वर्तते ज्ञाननयः। कः वर्तते? एकः वर्तते शब्दनयः। कः वर्तते? तृतीयस्तावत् कः वर्तते? अर्थनयः। भवद्भिः पठितमेव। इदानीं तावत् प्रथमः कः? ज्ञाननयः। अस्माकं मनसि घटपदा नाम घटविषयस्य यद् ज्ञानम् अस्माकं मनसि अथवा ज्ञाने भवति, तद् ज्ञानमपि घटः इत्युच्यते ज्ञाननयेन। स्वीकृतं भवद्भिः? अवगतं? यथा अथवा कमलविषयी यद् ज्ञानं वर्तते, तस्य ज्ञानस्य कमलसंज्ञा भवितुम् अर्हति ज्ञाननयेन। पुनस्तावत् शब्दनयः कः भवति इति चेत्, यदि अत्र मया अत्र लोकः इति शब्दः उक्तः वर्तते, लिखितः वर्तते। अत्र लोकः वर्तते, वस्तुतः अत्र लोकः नास्ति, तदानीमपि अत्र लोकः इति शब्दः लिखितः। तेन शब्दनयेन व्यवहारः अत्र कर्तुं शक्यते यदत्र लोकः वर्तते। अथवा अत्र केनचित् जनेन घटः इति शब्दः लिखितः, ग अनन्तरम् अ अनन्तरं ट अनन्तरम् अ अनन्तरं विसर्गः। अत्र घटः इति शब्दः लिखितः। तदानीं वक्तुं शक्यते अयं घटः। वस्तुतः कम्बुग्रीवादि मत्पदार्थः नास्ति, नाम मृत्तिकारूपः साक्षात् पदार्थः अस्ति न वा?
साक्षात् पदार्थः नास्ति, तदानीमपि अयं घटः इति वक्तुं शक्यते न वा? केन नयेन? शब्दनयेन। अनन्तरम् अर्थनयः, साक्षात् पदार्थः भवति, तस्य तत्संज्ञा अर्थनयेन भवति। यथा कम्बुग्रीवादिमत्पदार्थः अथवा मृत्तिकारूपः साक्षात् अत्र घटः इति पदार्थः वर्तते, तदानीं तस्य घटः इति संज्ञा केन नयेन? अर्थनयेन वक्तुं शक्यते। किं सर्वं मया उच्यते एतावत् पर्यन्तं भवद्भिः ज्ञास्यते यदा परिभाषा अस्माभिः अवलोक्यते तदानीम्। इदानीं शब्दनयः एकः, अर्थनयः द्वितीयः, ज्ञाननयश्च। तत्र शब्दनयस्य यः विषयः वर्तते, अनन्तरम् अर्थनयस्य यः विषयः वर्तते, तयोः द्वयोः मध्ये वाच्यवाचकभावसम्बन्धः वर्तते। किमुक्तम्? अर्थनयस्य एकः विषयः, अर्थनयस्य, शब्दनयस्य एकः विषयः, तयोः द्वयोः मध्ये कः सम्बन्धः? वाच्यवाचकसम्बन्धः। कः वाचकः? शब्दसमयस्य विषयः वाचकः भवति, अर्थसमयस्य विषयः वाच्यः भवति। स्वीकृतम्? इदानीं भवद्भिः ज्ञास्यते। अनन्तरं तावत् ज्ञाननयस्य यः विषयः वर्तते, अपरं तावत् शब्दनयस्य यः विषयः अर्थनयस्य, एकः ज्ञाननयस्य विषयः, अर्थनयस्य यः विषयः वर्तते, तयोः द्वयोः मध्ये विषयविषयीभावसम्बन्धः वर्तते। कः सम्बन्धः? विषयविषयीभावसम्बन्धः। तत्र ज्ञाननयस्य विषयः विषयी इत्युच्यते, अनन्तरम् अर्थनयस्य विषयः इत्युच्यते। नाम ज्ञानं विषयीकरोति, अत एव विषयी इत्युच्यते। अनन्तरं च साक्षात् यः विषयः वर्तते, यस्य नाम विषयनं क्रियते ज्ञाने, सः विषयः साक्षात् अर्थनयस्य विषयः वर्तति। तत्र सम्बन्धे तस्य विषयसंज्ञा, ज्ञानस्य च विषयीसंज्ञा इति विषयविषयीभावसम्बन्धः तयोः द्वयोः मध्ये वर्तते। कयोः मध्ये? ज्ञाननयस्य विषयस्य, अनन्तरं तावत् अर्थनयस्य विषयस्य, तयोः द्वयोः मध्ये कः सम्बन्धः? विषयविषयीभावसम्बन्धः इति सम्बन्धः वर्तते। इदानीं किं क्रियते इति चेत् द्रव्यागमरूपशब्दसमयेन, अत्र प्रथमः कः उक्तः? शब्दसमयः। शब्दसमयस्य अथवा समयशब्दस्य द्रव्यागमः इति अर्थः केन नयेन वक्तुं शक्यते? शब्दसमयस्य द्रव्यागमः इति अर्थः कृतः, सः आगमशब्दस्य अर्थः केन नयेन वक्तुं शक्यते? शब्दनयेन। सरलमेव, तत्र शब्दाः एव निगदिताः अत्र सन्ति। अपरं तावत् ज्ञानसमयः, तस्य च अर्थः भावागमः, तस्य आगमसंज्ञा केन नयेन अथवा समयसंज्ञा केन नयेन? ज्ञाननयेन। अनन्तरम् अर्थसमयः, तस्य च कः अर्थः? अर्थागमः इत्येव अर्थः, तस्य आगमसंज्ञा केन नयेन? अर्थनयेन। अत्रापि समयशब्दस्य आगमशब्दस्य वा लोकः अर्थः केन नयेन? अर्थनयेन भो। अर्थनयेन अत्र लोकः समयशब्दस्य अर्थः भवति इति प्रतिपादितं। मया पूर्वं किम् उक्तम् इति चेत् प्रमाणं प्रस्तोतव्यं। तत्र अत्र प्रमाणं किम् अस्ति इति चेत् नयः प्रमाणं साक्षात् वर्तते। यतोहि अर्थनयेन, किं वदामि, अर्थनयेन आगमशब्दस्य अर्थः लोकः इति वक्तुं शक्यते। पुनः अत्र परिभाषा वर्तते, तदपि अवगन्तव्या वर्तते। इदानीम् अहं वच्मि, द्रव्यागमरूपशब्दसमयेन वाच्यः, यतोहि वाच्यवाचकसम्बन्धः भवति इति उक्तं। तत्र शब्दसमयः यः भवति, पुनश्च अर्थसमयः यः भवति। अर्थसमयः अर्थनयस्य विषयः, शब्दसमयः शब्दसमयस्य विषयः, तयोः द्वयोः सम्बन्धः विवक्षितः न वा? कः सम्बन्धः विवक्षितः? वाच्यवाचकसम्बन्धः विवक्षितः। अत एव अत्र लिखितं वर्तते द्रव्यागमरूपशब्दसमयेन वाच्यः। वाचकः कः? शब्दसमयः। वाच्यः कः? अर्थसमयः वाच्यः भवति। अत एव परिभाषायाम् एकं विशेषणं प्रदत्तं वर्तते, द्रव्यागमरूपशब्दसमयेन वाच्यः इति। अवगतं तद्विशेषणं? काचित् बाधा अस्ति? नास्ति। अनन्तरं
भावश्रुतरूपज्ञानसमयेन परिच्छेद्यः, परिच्छेद्यो नाम ज्ञेयः अथवा विषयी इत्यपि वक्तुं शक्यते। पूर्वमपि एतादृशः शब्दः आगतः परिच्छित्ति इति, तत्रापि ज्ञानम् इत्येव अर्थः स्वीकर्तव्यः। इदानीं भावश्रुतरूपज्ञानसमयेन परिच्छेद्यः, एकः ज्ञानसमयः, अपरस्तावत् अर्थसमयः। अर्थसमयः अर्थनयस्य विषयः, ज्ञानसमयः ज्ञाननयस्य विषयः। तयोः द्वयोः मध्येपि सम्बन्धः विवक्षितः न वा? विवक्षितः। कः सम्बन्धः? परिच्छेद्यपरिच्छेदकभावसम्बन्धः इत्यपि वक्तुं शक्यते, विषयविषयीभावसम्बन्धः इत्यपि वक्तुं शक्यते। अत्र पुनः परिच्छेद्यः नाम भावश्रुतरूपज्ञानसमयेन परिच्छेद्यः नाम ज्ञेयः यः भवति तादृशः अर्थसमयः। अनन्तरं पञ्चानाम् अस्तिकायानां यः समूहः वर्तते, लोकः वर्तते, वस्तुतः अस्माभिः उच्यते द्रव्याणां समूहः लोकः, तथैव अत्र पञ्चास्तिकायानां समूहः लोकः इत्येव तृतीयं विशेषणम्। इति त्रीणि विशेषणानि उक्तानि कस्य? अर्थसमयस्य। एतादृशः अर्थसमयः भवति इति भण्यते नाम कथ्यते इति टीका अस्माभिः पठिता वर्तते। के अर्थाः समयशब्दस्य आगताः इदानीं मूलायां गाथायां समयः शब्दः आगतः, तस्य च के अर्थाः भवितुं शक्नुवन्ति? प्रथमः शब्दसमयस् इति तु भेदाः सन्ति, शब्दसमयः, ज्ञानसमयः, अर्थसमयः। समयशब्दस्य कः अर्थः आगतः? समयशब्दस्य कः अर्थः आगतः? द्रव्यागमः इत्येव अर्थः। अर्थसमयस्य तावत् द्रव्यागमः इति अर्थः भवति। सर्वम् उक्तं, परन्तु किम् उक्तम् इति न ज्ञायते। तथा न, किम् उक्तं? शब्दसमयस्य कः अर्थः आगतः? द्रव्यागमः। ज्ञानसमयस्य कः अर्थः आगतः? भावागमः। अनन्तरम् अर्थसमयस्य कः अर्थः आगतः? अर्थागमः। द्रव्यागमः कीदृशः? शास्त्ररूपः, आगमरूपः साक्षात्। भावागमः कीदृशः? ज्ञानरूपः, सम्यक् ज्ञानरूपः। अनन्तरम् अर्थागमः कीदृशः? लोकरूपः इत्येव समयशब्दस्य अर्थाः सन्ति। तत्रापि प्रकृते समयशब्दस्य एतादृशः नाम त्रयो अर्थाः कृताः वर्तन्ते। तत्रापि लोकः इत्येव अर्थः स्वीकर्तव्यः वर्तते प्रकृते। इदानीम् अस्माभिः सम्पूर्णा व्याख्या कृता वर्तते। तत्रापि अस्माभिः भावागमरूपः यत् नाम भावागमरूपं यत् सम्यक् ज्ञानं वर्तते तदस्माकं भवेदेव इति मङ्गलकामनया विरम्यते। ओम नमः सिद्धे।